चतुर्भुजो जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो देवगर्भश्चन्द्रसूर्यविलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परोहरिः दीनबन्धुर्दया सिन्धुः कृपाळुः जनरक्षकः कम्बुपाणिः चक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शक्रभूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः तार्क्ष्योऽध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यारिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्म विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः श्रीरामः सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णुर्प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महजशः महर्षिः कपिलाचार्यो लोकचारी सुरोहरिः आत्मा च जीवपाणश्च शूरः संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकः पद्मपत्र विशालाक्षः पद्मगर्भ परोहरिः पद्महस्तो देवपालो दैत्यारी दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुरानरसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथः प्रीतिदश्च सर्वदेवप्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधिः प्रजापतिः भृगुपति भार्गवो नीलसुन्दरः जोगमाया गुणारूपो जगज्योनीश्वरो हरिः आदित्यः प्राणयोद्धारी आदौ संसारपालकः कृपाविष्टः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतपतिर्ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जले स्थितः ब्रह्म विष्णु दृष्णिपालः परमोऽमृतदायकः परमानन्दसम्पूर्णः पुण्यदेहः परायणः धनी च धनदाता च धनगर्भो महेश्वरः आसपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वशिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी
जितेन्द्रियाः महामूर्तिर्विश्वमूर्तिर्महाबुद्धि पराक्रमः सर्वबीजार्थचारी च द्रष्टवेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुतां पतिः मनोबुद्धिरहङ्कार कामाद्रिक्रोधनाशनः कामदेवः कामपालः कामङ्गः कामवल्लभः शत्रुनाशी कृपा सिन्धुर्कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धु पिता सखा बालवृद्धस्तनूरूपो विश्वकर्मा बडो बड़ा अनेकमूर्तिः सततं सत्यवादी सतङ्गतिः लोकब्रह्मा बृहद्ब्रह्मा स्थूलब्रह्मा सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतस्य भूपतिः दुर्गपालः क्षेत्रनाथो रतीशो रतिनायकः बलि विश्व बलाचारी बलदो बलि वामनः दरः सहस्रचन्द्रः परमः परपालकः अकारादि मकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमापाश्च स्वाहाकारः स्वधाकारः मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो नृहरिः नरपालकः वनमाली देहधारी पद्ममाली विभूषणः मल्लिकामालधारी च जातिज्योतिप्रियः सदा बृहत्पिता महापिता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बलो राज्ञं माङ्गल्यं सर्वमङ्गल सर्वबलो देहधारी राज्ञं च बलदायकः नानापक्षी पतङ्गानां पावनो परिपालकः वृन्दावन विहारी च दिव्यस्थल विहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः तत्त्वं रजस्तमो बुद्धिरहङ्कार परोपिता आकाशङ्गः रविः सोमो धरित्रीधरणीधरः निश्चिन्तो योगनिद्रश्च कृपालुः देहधारकः सहस्रशीर्षा श्रीविष्णुर्नित्यो जिष्णुर्निरलयः कर्ता हर्ता च धाता च सत्यदीक्षादिपालकः कमलाक्षः स्वयं भूतः कृष्णवर्णो वनप्रियः कल्पद्रुमः पादपारिः कल्पकारी स्वयं हरिः देवानां च गुरुः सर्व देवरूपो नमस्कृतः निगमागमचारी च कृष्णगम्य स्वयं जसः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवानां परमात्मा च जगद्वन्द्यः परोजमः भूतवासी परोक्षश्च सर्ववासी चराश्रयः भागीरथी मनोबुद्धिर्भवं मृत्युः परिस्थितः संसार प्राणयी प्रीतः संसार रक्षः सदा नानावर्णधरो देवो नानापुष्पा विभूषण नन्दध्वजो ब्रह्मरूपो गिरिवासी
मायाधरो वर्णधारी जोगीशः श्रीधरो हरिः महाज्योतिर्महावीर्यो बलवंश बलोद्भवः भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्यः सुरदेवः सुरेश्वरः अष्टमूर्तिधरो रुद्र इच्छामूर्तिः पराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दीनपो दीनपालश्च दिव्यसिंहो दिवाकरः अनाभोक्ता सभोक्ता च अविर्भोक्ता परोपरः मन्त्रदो ज्ञानदाता च सर्वदाता परो हरिः परर्धिः परधर्मा च सर्वधर्मा नमस्कृतः क्षमादश्च दयादश्च सत्यदः सत्यपालकः कंसरिः केशिनाशी च नाशनो दुष्टनाशनः आण्डव प्रीतिदश्चैव परमः परपालकः जगद्धाता जगत्कर्ता गोपगोमच्छपालकः सनातनो महाब्रह्म फलदः कर्मचारिणां परमः परमानन्दः परर्धि परमेश्वरः शरणः सर्वलोकानां सर्वशास्त्र परिग्रहः धर्मकृतिर्महाधर्म धर्मात्मा धर्मबान्धवः मनः कर्ता महाबुद्धिर्महामहिमदायकः भूर्भुवस्वः महामूर्तिः भीमो भीमा पराक्रमः भूतात्मको देवः पद्यमूर्तिः परत्परः विश्वकारो विश्वगर्वः सुरोहाच सुरेश्वरः भुवनेशः सर्वव्यापी भवेशः भवपालकः दर्शनीयश्चतुर्वेदः शुभङ्गो लोकदर्शनः श्यामळः शान्तमूर्तिश्च सुशान्तश्च तुरुतमः सामप्रीतिश्च रुक्प्रीतिर्जजुषोर्धर्वणप्रियः श्यामचन्द्रश्चतुर्मूर्तिश्चतुर्बाहुश्चतुर्गतिः महाज्योतिर्महामूर्तिर्महाधामा महेश्वरः अगस्ती वरदाता सर्वदेव पितामहः प्रह्लादस्य प्रीतिकरो ध्रुवाभिमानतारकः मण्डितः सूतनूर्दाता साधुभक्तिप्रदायकः ओङ्कारश्च परं ब्रह्म ॐ निरालम्बनुरहिः सद्गतिः परमोहंसो जीवात्मा जननायकः मनश्चिन्त्यश्चित्तहारी मनोज्ञश्च पराधिकः ब्राह्मणो ब्रह्मजातीनाम् इन्द्रियाणां गतिः प्रभु विपादादूर्ध्वो सम्भूतो विराट् चैव सुरेश्वरः परात्परः परः पादः पद्मस्थः कमलासनः नानासन्देहविषयस्तत्त्वो ज्ञानाभिनिवृतः सर्वज्ञश्च जगद्बन्धुर्मनोजज्ञतकारकः मुखसम्भूतविप्रस्तु बाहुसम्भूतराजकः भरवैश्यः पदो भूतः शूद्रो नित्यो परित्यक्तः जानीमानि वर्णरश्च सर्वदः सर्वभूषितः अनादिवर्णसन्देहो नानाकर्मोपरिष्ठितः श्रद्धि धर्मसन्देहो ब्रह्मदेहः स्मृतननः सम्बरारि
सत्त्ववर्धनः सकलं सर्वभूतानां सर्वदाता जगन्मयः सर्वभूतहितैषी च सर्वप्राणिहिते रतः सर्वदा देहधारी च पटतो पटुगः सदा सर्वकर्म विधाता च ज्ञानदः करुणान्वकः पुण्यसम्पत्तिदाता च अर्थहर्ता तथैव च सदा नीलाद्रिवासी च नदास्यश्च पुरन्दरः नरो नारायणो देवो निर्मलो निरुपद्रवः ब्रह्मशम्भुः सुरश्रेष्ठः कम्बुपाणिर्बलोऽर्जुनः जगद्धाता चिरायुश्च गोविन्दः गोपवल्लभः देवो देवो महाब्रह्म महाराजो महागतिः अनन्तो भूतनाथश्च अनन्तो भूतसम्भवः समुद्रपर्वतानां च गन्धर्वाणां तथाश्रयः श्रीकृष्णो देवकी पुत्रो मुरारिर्वेणुहस्तकः जगत्स्थायी जगद्व्यापी सर्वसंसारभूतिदा रत्नगर्भो रत्नहस्तो रत्नाकर सुतपतिः कन्दर्परक्षकारी च कामदेव पितामहः कोटिभास्कर संज्योतिः कोटिचन्द्र सुशीतलः कोटिकन्दर्पलावण्यः काममूर्तिर्बृहत्कपाः मथुरापुरवासी च द्वारिको द्वारिकापतिः वसन्त ऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्याम घनाघन समद्युतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पसत्यनाथः सत्यचारी सत्यवादी सदस्थितः चतुर्मूर्तिश्चतुर्बाहुः चतुर्युगपतिर्भवः रामकृष्णो युगान्तश्च बलभद्रो बलबली लक्ष्मीनारायणो देवः शालग्रामशिलप्रभुः प्राणपानः समानश्चोदानव्यानौ तथैव च पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके